कल्याणवृष्टिभिर्वामृतपूरिताभिः लक्ष्मी स्वयंवरणमङ्गलदीपिकाभिः सेवाभिरम्भ तव पाद सरोजमूले नाकारि किं मनसि भाग्यवतां जनानाम् एतावदेव जननी स्पृहणीयमास्ते त्वद्वन्दनेषु सलिलस्थगिते च नेत्रे सान्निध्यमुद्यतरुणायुतसोदरस्य तद्विग्रहस्य परया सुधया प्लुतस्य येष त्वनाम करुषात् प्रतिभान सन्ति ब्रह्मादयः प्रतिभवं प्रलयाभिभूताः एकः स एव जननी स्थिरसिद्धिरास्ते यः पादयोस्तव सकृत्प्रणतिं करोति लब्ध्वा सकृत्त्रिपुरसुन्दरितावकीर्णम् कारुण्यकन्दरितकान्तिभरं कटाक्षम् कन्दर्पकोटिसुभगास्त्वयि भक्तिभाजः सम्मोहयन्ति तरुणीर्भुवनत्रयेऽपि ह्रीङ्कारमेव तव नाम गृह्णन्ति वेदा मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे त्वस्त्वं श्रुतं यमभटाभिभवं विहाय देव्यन्ति नन्दनवने सह लोकपालैः अन्तःपुरामधिगलं परिपीयमानः क्रूरः कथं न भविता गरलस्य वेगः नाश्वासनाय यदि मातरिदं तवारम् देहस्य शश्वतमृताप्लुतशीतरस्य सर्वज्ञतां सदसि वाक्पटुतां प्रसूते देवी त्वदङ्घ्रिसरसीरुभयो प्रणामः किं च स्फुरन् मकुटमुज्ज्वलमातपत्रम् द्वे चामरे च महतीं वसुधां ददाति कल्पद्रुमैरभिमत प्रतिपादनेषु कारुण्यवारिधिविलम्ब भवत्कटाक्षैः आलोकय त्रिपुरसुन्दरि मामनारम् त्वय्येव भक्तिभरितं त्वयि भद्रतृष्णम् हन्तेतरेष्वपि मनांसि निधाय जान्ये भक्तिं वहन्ति किल पामरदैवतेषु त्वामेव देवि मनसा समनुस्मरामि त्वामेव नौमि शरणं जननी त्वमेव लक्ष्मीषु सरस्वपि कटाक्षनिरीक्षणानाम् आलोकयन् त्रिपुरसुन्दरि मां कदाचित् नूनं मया तु सदृशः करुणैकपात्रम् जातो जनिष्यति जनो न च जायते वा ह्रीं प्रतिदिनं जपतां तवाख्याम् किं नाम दुर्लभमिह त्रिपुराधिवासे माला किरीट मदवारणमाननीया तां सेवते वसुमति स्वयमेव लक्ष्मीः सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षि त्वद्वन्दनानि दुरिता हरणोद्यतानि मामेव मातरनिशं कलयन्तु नार्यम् कल्पोपसहृदिषु कल्पितताण्डवस्य देवस्य खण्डपरशौ परभैरवस्य
पाशाङ्कुशैक्षवशरासन पुष्पबाणा सा साक्षिणे विजयते तव मूर्तिरेका लग्नं सदा भवतु मातरिदं तवार्कम् तेजः परं बहुलकुङ्कुमपङ्कशोणम् भास्वत्किरीटममृतांशकलावतंसम् मध्ये त्रिकोणनिलयं परमामृतार्द्रम् ह्रीङ्कारमेव तव नाम तदेव रूपम् त्वन्नाम दुर्लभमिह त्रिपुरे गृह्णन्ति त्वत्तेजसा परिणतं वियदाति भोगम् सौख्यं तनोति सरसेरुहसंभवादे ह्रीङ्कारत्रयसम्पुटेन महता मन्त्रेण सन्देपितम् स्तोत्रं यप्रतिवासरं तव पुरो मातर्जपेन्मन्त्रवित् तस्य क्षोणिभुजौ भवन्ति वशगा लक्ष्मीश्चिरस्थायिनी वाणी निर्मलसूक्तिभारभरिता जागर्तिदीर्घं वयः वाणी निर्मलसूक्तिभारभरिता जागर्तिदीर्घं वयः।